श्री हयग्रीवस्तुतिः। लसदास्य हयग्रीव लसदोष्ठद्वयारुण लसद्दन्तावली शोभ हयग्रीव लसत्स्मित लसत्फाल हयग्रीव लसत्कुन्तलमस्तक लसत्कर्ण हयग्रीव लसन्नयन पङ्कज लसद्वीक्ष हयग्रीव लसद्भ्रूमण्डलद्वय लसद्ग्रीव हयग्रीव लसद्धस्तलसद्भुज लसत्पार्श्वलसत्पृष्ठ कक्षां सयुगसुन्दर हयग्रीव लसद्वक्षः स्तनमध्यवलित्रय हयग्रीव लसत्कुक्षे लसद्रोमलताञ्चित हयग्रीव लसन्नाभे लसत्कटियुगान्तर लसदूरो हयग्रीव लसज्जानुयुगप्रभ हयग्रीव लसज्जङ्गा युग्मपादाम्बुजद्वय हयग्रीव लसत्पादतलरेखारुणाद्युते लसन्नखाङ्गुलीशोभ हयग्रीवातिसुन्दर लसत्किरीटकेयूर कङ्कणाङ्गदकुण्डल हयग्रीव लसद्रत्न हारकौस्तुभमण्डन हयग्रीव लसन्मध्य लसच्चन्दनचर्चित लसद्रत्नमयाकल्प श्रीवत्सकृतभूषण हयग्रीव लसत्काञ्ची रत्नकिङ्किणिमेखल हयग्रीव लसद्वस्त्र मणिनूपुरमण्डित हयग्रीवेन्दुबिम्बस्थ लसच्छङ्खाक्षपुस्तक लसन्मुद्र हयग्रीव लसदिन्दुसमद्युते हयग्रीव रमाहस्त रत्नकुम्भसृतामृत हयग्रीव समानश्री चतुरूपोपसेवित हयग्रीव सुरश्रेष्ठ हयग्रीव सुरप्रिय हयग्रीव सुराराध्य जयशिष्ट जयेष्टद हयग्रीव महावीर्य हयग्रीव महाबल हयग्रीव महाधैर्य जय दुष्टविनष्टिद भयं मृत्युं क्षयं व्यर्थव्ययं नानामयं च मे हरे संहर दैत्यारे हरे नरहरे यथा भक्तिं शक्तिं विरक्तिं च भुक्तिं मुक्तिं च युक्तिद हरे मे देहि दैत्यारे हरे नरहरे यथा सदा सर्वेष्टलाभाय सर्वानिष्टनिवृत्तये हयग्रीवस्तुतिः पाठ्या वादिराजयतीरिता चिन्तामणिर्हयग्रीवो वशे यस्य निषेवितः सोऽपि सर्वार्थदो नृणाम् किमुतासौ हयाननः।